नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः इति अग्रिम नामानि। तत्र गतदिने सदा योगी वीरः इति नामद्वयं चर्चितं। दो नाम चर्चा किए थे। सदा योगी वीरः, वीरान् हन्ति, वीरान् राक्षसान्, शूरान् राक्षसान् हन्ति, अथवा वीराणां वीरः महावीरः इति अपि तस्य नाम। तत्र वीरः वीरहन्ता वीर पुनः सदा योगी, सदा सर्वदा योगे योगेश्वरो भूत्वा तिष्ठति, सर्वदा सदा युक्तः भवति इति सदा योगी इति चर्चितम्। अद्य माधवः मधुः अतीन्द्रियः महामायः महोत्साहः महाबलः इत्यादि अस्ति। अधुना नामत्रयं पश्यामः। आदौ माधवः मधुः अतीन्द्रियः, एतत् त्रयं नाम। माधवः मधुः अतीन्द्रियः। अधुना माधवः इति शब्दं शृणुमः। माधव इति शब्दं कुत्र श्रुतं? श्लोकादिषु श्रुतं। हम श्लोकों में सुने थे। अच्युतम केशवम रामनारायणं श्रीधरं माधवं गोपिका वल्लभम् इति प्रसिद्धमस्ति श्लोकं। माधवम् इति अत्र माधव शब्दः। अथवा चलच्चित्रादिषु हे केशव, हे माधव, हे गोविंद, रक्ष रक्ष, पाहि पाहि परमानंद इति एवं माधव इति शब्दं शृणुमः। माधव शब्द को सुनते हैं। पुनः अन्य अन्य स्तोत्रेषु गानेषु, अन्य अन्य गान स्तोत्र इत्यादि में माधव शब्दं सर्वे साधारणम् अस्ति। भारते भारतीयाः सामान्यतया शृण्वन्ति। श्रीकृष्णस्य कृते एतन्नाम सर्वदा प्रयुज्यते। माधव माधव, हे माधव, हे गोविंद, हे मुकुंद, हे मुरारे इति माधव इति प्रसिद्धं नाम श्रीकृष्णस्य। तर्हि गतदिने चिन्तितमासीत् माधवः। धवः इति शब्दस्य अर्थः स्वामी इति। धवः इति शब्दस्य स्वामी इति अस्ति। एकवारं कोशे एकवारं धवः इति शब्दम् अन्विषामि। माधवः अन्विषन् अस्मि। कोशः अपि अन्विषन्। धवः इति पुल्लिङ्गस्य शब्दः। धुनोति धावयति इति वा धवः? धुनोति धावयति। धुनोति इति शब्दस्य अर्थं न जानामि। धावयति, जो दौड़ाता है वह धव है। तर्हि धू वा पतिः इत्यर्थः। पति पतिः इत्युक्ते धवः। मा इति शब्दस्य लक्ष्मी इत्यपि अस्ति अर्थः। मा शब्दस्य लक्ष्मी, लक्ष्म्यः कृते अपि मा शब्दः अस्ति। माधवः इत्युक्ते लक्ष्मीपतिः इति एकः अर्थः भवितुमर्हति। तर्हि धवः पतिः, यथा हरिवंशे भविष्यपर्वणि मा विद्या च हरेः प्रोक्ता, तदेव अधुना मा विद्या च हरेः प्रोक्ता तस्य ईशो यतो भवान् तस्मान् माधव नामासि धवस्वामीति शब्दितः। मा इति शब्दः विद्या, हरेः विद्या एव मा इति प्रोक्ता। मा शब्देन हरेः विद्या उक्ता। तस्य ईशो यतो भवान्, यतः त्वं तस्य अधिपतिः,
तस्मान् माधव नामासि, तदर्थम त्वं माधव नामासि, माधव नाम है तुम्हारा। धव स्वामी इति शब्दितः, धवः इति स्वामी इति शब्दितः। धवः इति शब्दस्य नरः इति अपि अर्थः अस्ति। नरः इत्युक्ते मनुष्यः। यथा पंचतंत्रे शौचविशिष्टयाप्यस्ति किंचित् कार्यं क्वचिन्मृदा निर्धनेन धवेनेह, निर्धनेन धवेनेह न तु किंचित् प्रयोजनं। निर्धनेन धवेन विशिष्टयाप्यस्ति, शौच विशिष्टयापि अस्ति, शौच विशिष्टयापि अस्ति किंचित् कार्यं क्वचिन् मृदा निर्धनेन धवेनेह। निर्धन पतिः अस्ति चेत् न तु किंचित् प्रयोजनम् इति। पतिः इत्युक्ते स्वामी अधिपतिः निर्धनः अस्ति चेत् किंचित् प्रयोजनं नास्ति। धूर्तः, धवः इति धूर्तः इत्यपि अत्र दत्तमस्ति, मेदिनी इति कोशः। अथवा स्वनामख्यात वृक्षः, वृक्षस्यापि धवः इति एकम् अस्ति। बिल्वार्क, बिल्वार्क खदिराकीर्णं कपित्थ धव संकुलम् इति महाभारते धव इति शब्दः वृक्षस्य कृते अपि प्रयुक्तः, किसी वृक्ष के विषय में भी प्रयुक्त है। तत्परिहारः धुरन्धरः, शाक शाकटाख्यः इति रत्नमाला। दृढ़तरुः, दृढ़तरुः दृढवृक्षः इति चत्वारि। गौरः, गौरः इत्युक्ते न श्रूयते वा? श्रूयते वा? श्रूयते। अस्तु, अधुना सम्पर्कः नष्टः आसीत्। अधुना श्रूयते वा? श्रूयते। तस्मान् माधव, तत्र धवः इति क्षम्यतां वृक्षस्य कृते। क्षम्यतां माधवः मधुनसः प्रबन्धः अस्ति। माधवः मधु द्रष्टव्यं, मधु इति शब्दस्य कः अर्थः इत्यपि पश्यामः, तदा ज्ञायते। अधुना पुनः शकटाख्यः इत्यपि एकम् अस्ति, शकटः इति। माधव धवः इति एकः शकटः अपि अस्ति। शकटः इत्युक्ते बुलक् कार्ट् इति वदन्ति खलु तत्। दृढतरुः, गौरः वैट्, गौरः कषायः, मधुरत्वाक् मधुरत्वक्, शुष्कवृक्षः पाण्डुतरुः, धवलः, पाण्डुरः इत्येवम् एवं किमपि अस्ति। अस्य गुणाः कषायत्वं, कटुत्वम् इत्युक्ते धवः इत्यस्य गुणाः। अन्यच्च शीतत्वं, मधुरत्वम् इत्यादि गुणाः सन्ति। धवो घटो नन्दी, नन्दितरुस्थिरो धरो धुरन्धरः। धवः शीत प्रमेहार्षः पाण्डुपित्त कफापः। धवः इति वृक्षस्य एवम् अस्ति। तदेव धवः इति शब्दः यदि पतिः नास्ति चेत् तस्याः कृते किं वदन्ति? विधवा इत्युक्ते धवेन वियुक्ता अस्ति, धव से वियुक्त है, अतः विधवा इति। पत्नी, काचन पत्नी अस्ति, तस्याः पतिः मृतः, तर्हि तस्याः नाम किं भवति? विधवा। तस्य धवः नास्ति, पालकः पतिः नास्ति इति। तत्र मास्टर्, लॉर्ड इत्यादि अस्ति।
धवः कम्पनः इत्यपि अस्ति। धवः नाम कम्पनः। मनुष्यः, पतिः, मालिकः, मालिक्। अस्तु, एवं तत्र धवः इति शब्दः उच्यते। उपसर्गार्थ चन्द्रिका। साधवः, तत्र साधवः इत्यत्रापि साधु। सिन्धवः, साधवः, सिन्धवः, राजन्यबन्धवः। अत्र अत्र अन्यः अर्थः अस्ति। वैयाकरण। अस्तु, वाक्यप्रदीपिका। अस्तु, अधुना अत्र समापयामि। इत्युक्ते एतत् समापयामः। धवः, माधवः इत्युक्ते लक्ष्मेः पतिः, लक्ष्मीपतिः इति तत्र चिन्तयामः। लक्ष्मीः विद्या, विद्यालक्ष्मी, विद्यापतिः, विद्यास्वामी इति माधवः। तर्हि का नाम मा, मा इति शब्दं केवलम् एकवारं पश्यामि। कोशान्वेषः। अधुना मा इति केवलं शब्दं, मा इति शब्दमेव केवलं पश्यामि चेत् मा इति शब्दस्य लहि इति अस्ति। मूलम् इन्दिरा लोकमाता मा क्षीरोदततनया रमा भार्गवी लोकजननी क्षीरसागरकन्यका इति तत्र एतस्य अमरकोशे श्लोकः अस्ति। लक्ष्म्यः अन्यनामानि, लक्ष्मीका अन्य नाम इन्दिरा लोकमाता, लोकस्य माता इन्दिरा लोकमाता, माता माँ क्षीरोदतनया रमा, क्षीरोदतनया रमा भार्गवी लोकजननी क्षीरसागरकन्यका इति मा इति शब्दस्य अर्थः एवमस्ति। पुनः मा वारणं, युक्ते द्वे साम्प्रतं स्थाने अभीक्ष्णं शश्वदनारते अभावे नह्यनो नापि मास्म मालं च वारणे। मास्म मा अलं, मा इत्युक्ते अलं पर्याप्तं, वारणम् इत्युक्ते मा करोतु, डोंट डू, डोंट इति अर्थे वारणं, वारणार्थं मा इति शब्दस्य डोंट डू, मा करोतु इति। इत्यपि एकः मा इति शब्दस्य द्वितीयः अर्थः। मा इति शब्दस्य माने, मानार्थे, मापनम् इति वदन्ति खलु, मायते, माति इति। पुनः माने, तत्र श्रुत्या धर्मं मीयते यः, श्रुत्या धर्मं यः मीयते इति हलायुधः। माने, मानम् इति अपि बहवः अर्थाः सन्ति। माति भूमिं नलेन राजा, नलेन भूमिं माति, पृथिवीं मानं, पृथिव्याः मेजर्मेंट करोति इति मानं, मा इति। मान्ति मानिनो यस्य यशस्त्रिभुवनोदरे, मान्ति मानिनो यस्य यशस्त्रिभुवनोदरे। वारण मानिनः ये मेजरमेंट करने वाले, मान्ति मानं कुर्वन्ति, एतस्य यशः मान्ति इति एवं तस्ति। वारणम् इत्यपि, वारणम् इत्युक्ते निवारणं, मा करोतु, मा निषाध प्रतिष्ठां त्वम् इति। पुनः
स्त्री इत्यपि अस्ति। मा इति शब्दस्य अर्थः स्त्रीः, स्त्री, लक्ष्मीः इत्यपि। मारमा, सुषमा, चारुरुचा, मारबन्धूत्तमा, मात्तधूर्ततमा वासा, सा वामा मेस्तु मारमा इति किमपि मामा मामा इति बहु प्रयोगः अत्र अस्ति। मारमा, सुषमा, चारुरुचा इत्येवम् अत्र मा त्रिषु लिङ्गेषु त्वामौ द्वितीयायाः। अस्तु, एवं वाचस्पत्यं मा शब्दस्य मीयते अमिति, अमित ममे। मा इति शब्दस्य मध्यमस्वरः इत्यपि अस्ति। सरिगम पदनिसा इति वदन्ति खलु, तत्र मध्यमस्वरः मा इत्यपि वदन्ति। मा स्त्रीलिङ्ग लक्ष्मीः। जननी इत्यपि अस्ति अर्थः। बुद्धिः इत्यपि अस्ति। बुद्धिः, ज्ञानं, मेधा इत्यपि मा। प्रमाणम् अथवा मेजर्मेण्ट् इत्यपि। मा इत्यस्य तत्र किं वदन्ति, तटः इत्यपि, नदीतटः, नदीतटः, तटः इत्यपि भवति। मध्यमप्रदेशः मा इति, प्रतिषेधार्थमपि मा इति भवति। अस्तु, मा चैनम् अभिभाषथः इत्येवं तत्र मा इति शब्दस्य अन्य अन्य प्रयोगाः बहवः सन्ति। मा, मदर, मेजर, अथॉरिटी, लाइट, नॉलेज, बिल्डिंग इति। माधवः इति शब्दस्य एवमेवम् अर्थः भवति। तर्हि लक्ष्मीपतिः, यथा अहं तत्र कः अस्ति माधवः, तत्र कियदस्ति लक्ष्मी नाम कियदस्ति, तस्य व्याप्तिः कियदस्ति, तस्य कियत् लक्ष्मी अस्ति, कियत् ज्ञानमस्ति। ज्ञानपतिः इति चिन्तयामः चेत् कितना ज्ञान। अहमपि माधवः अस्मि, ममापि लक्ष्मी अस्ति, ममापि सम्पदस्ति। अहम् अत्र, मम समीपे 10 तत्र गाडी अस्ति, 10 वाहनानि सन्ति, पुनः 20 अट्टात्मकं भवनमस्ति, 20 मंजिल का भवन है। अहमपि माधवः अस्मि, एतत् सर्वं माधवः अस्मि इति चिन्तयामः चेत्, यद्यपि मम समीपे एतावदस्ति इति यद्यपि चिन्तयामः, तथापि अस्माकं भोगः कियत् भवति एकस्मिन् समये। एकस्मिन् समये किञ्चिदेव तस्य भोगः भवितुम् अर्हति, एकं। पुनः तत् यावदपि तत्र अस्माकं सम्पत् भवतु, अहं यथा इच्छामि तथा सर्वथा तस्य प्रयोगं कर्तुं शक्नोमि वा? सम्पद् यावदपि भवतु, सम्पूर्णं जगन्मध्ये मम आपणानि सन्ति, एव्रिवेर् इन् वर्ल्ड् मम आपणानि सन्ति। तत्र सर्वत्र मया धनसङ्ग्रहः भवति, सर्वत्र अहं धनं सङ्गृह्णामि, तथापि तस्याः लक्ष्मेः प्रयोगः यथा अहम् इच्छामि तथा भवति वा? तस्याः सा मया लक्ष्मी यथा अहं वदामि तथा सा नर्तति वा, यथा सा तथा करोति वा इति चेत् नास्ति। एकस्मिन् दिने करोति, अन्यस्मिन् दिने न करोति। एकस्मिन् दिने वशे भवति धनम्, अन्यस्मिन् दिने परवशं गच्छति। एवं माधवः इत्युक्ते सम्पूर्ण जगत् यदस्ति तत्तु मा लक्ष्मी अस्ति, विद्या लक्ष्मी अस्ति, तस्य धवः अधिपतिः स एव भगवान् अस्ति, अथवा यः अस्ति स एव भगवान् इति माधवः। पुनः अतीन्द्रियः माधवो मधुः इति। यथा मधु परां प्रीतिमुत्पादयति, अयमपि तथेति मधुः। मधुः इत्युक्ते स्वीट् इति अर्थः। मधुः, यथा मधुः परमप्रीतिमुत्पादयति, प्रीतिमुत्पादयति, परां प्रीतिम्। ओ मधुः इति खादामः चेत् आहा इति भवति।
किं किम् अस्ति तत्र मधु मधुरे मधुरेषु बहु सम्यक् किं किं भवति किमपि गुडं खादामः चेत् आहा इति भवति अथवा किमपि फलं खादामः आहा इति सम्यक् भासते तत्र भिन्न भिन्न फलस्य भिन्न भिन्न मधुरत्वम् आम्रफलं खादामः चेत् अद्भुतम् इति भवति काचन प्रीतिः भवति तस्य भोजनकाले मनसि एकः सन्तृप्तिः भवति मधु तादृशप्रीतिः तथैव अयमपि अस्ति इति मधुः इति मधुः प्रियतमः मोदयति प्रियतर क्षम्यतां मोदयति मोदयति इति मधु अधुना एकवारं मधु इति शब्दम् अन्विष्यन् अस्मि मधु चैत्रमासः मधुः इत्यपि उच्यते स्यात् तपस्यः फाल्गुणिकः स्यात् चैत्रे चैत्रको मधुः मधुः इति चैत्रमासः इति उच्यते यथा चैत्रमासे आम्रफलम् उदेति मैंगो पुनः बहवः मधुराः भवन्ति तत्र मधुरक्षणाः भवन्ति वैशाखे माधवो राधो ज्येष्ठे शुक्रः शुचिस्त्वयम् इत्येवं तत्र अस्ति चैत्रिक मधु चैत्रिक मधु एते समानार्थक शब्दः पुनः पुष्पमधुः इति एकम् मेषकम्बल ऊर्णायुः शेषोर्णं शशलोमनि शशोर्णं शशलोमनि मधुक्षौद्रं माक्षिकादि मधुच्छिष्टं तु सत्थकम् इति किमपि अस्ति मेषकम्बल ऊर्णायुः शशोर्णं शशलोमनि किमपि मेषकम्बल इत्युक्ते मेष अजस्य कम्बलम् इति किमपि अस्ति कुत्र अस्ति इति न जानामि मकरन्द पुष्परस मधु मकरन्द पुष्परस पुष्पस्य रसं मकरन्दं मधु क्षौद्रमाक्षिक मधु इत्युक्ते मक्षिकस्य उच्छिष्टं मक्षिका मधुमक्षिका इति वदन्ति खलु तस्य उच्छिष्टं यत् संगृह्णाति तत् मधु हनी इति पुनः मधुक पुष्पकृत मद्यं मधुकपुष्पेण कश्चन मद्यपानं क्रियते तत् मधु इत्यपि वदन्ति शुण्डापानं मदस्थानं मधुवारा मधुक्रमाः मध्वासवो मधवको मधुमाध्वीकमद्वयोः इति किमपि श्लोकः अस्ति मध्वासवः माधवक मधु मार्द्वीक इति सुरा इत्यपि अस्ति मधु इति शब्दस्य सुरापानं सुरा संध्या प्रतिज्ञा मर्यादा श्रद्धा संप्रत्यय स्पृहा मधुमध्ये पुष्परसे क्षौद्रेऽप्यन्धं तमस्यपि इति किमपि सुरा हलिप्रिया हाला परिसृत वरुणात्मजा वरुणस्य पुत्री इति जलस्य तत्र पुनः गन्धोत्तमा उत्तमगन्धः भवति प्रसन्ना भवति पुनः इरा कादम्बरी परिसृत मदिरा इत्यपि तस्याः नाम कश्य मद्य वारुणी मधु हाल अनुतर्ष इत्यादि नामानि सन्ति पुष्पमधुः इति एकं संध्या प्रतिज्ञा मधु तत्र मकरन्द पुष्परस मधु इत्यादि अस्ति मन्यन्ते विशेषेण जानन्ति जनाः यस्मिन् मन्यन्ते विशेषेण जानन्ति इति मधुः मन प्लस फलपाटिन मीन् किमपि अस्ति धश्चान्तादेशः मद्यम् इत्यपि अर्थः मधुमदवीतव्रीडा
यथा तथा लपति सम्मुखं बाला। क्षीरम् इत्यपि अस्ति, मधु जलम् इत्यपि अस्ति। पुनः मधुररसः इति यावत् इति शब्दरत्नावली। मधुररसः एकः रसः, पुष्परसः, मरन्दः, मरन्दकः इत्यपि नाम अस्ति। पुनः मधु तु मधुरं कषायानुरसं वृक्षं एवं ब्रह्मणीयं मधु नवम नानाद्रव्यात्मकत्वाच्च योगवाहि परं मधु। तत्तु नानाद्रव्य रस गुण वीर्य विपाक विरुद्धानां पुष्परसाणां सविशत् इत्युक्ते तत्र मधुः इत्यस्य विवरणमेव। तत्तु नानाद्रव्य रस गुण वीर्य विपाक विरुद्धानां पुष्परसानां सविषमक्षिका सविषमक्षिका संभवत्वाच्च अनुष्णोपचारम् उष्णैर्विरुध्यते सर्वं शान्वयतया मधुः इति। किमपि मधु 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 इति बहु अस्ति। पुत्तिका भ्रमर बहवः विषयाः सन्ति मधु इति विषये। किं किं वदामि न जानामि। मधु उष्णैर्विरुध्यन्ते मधुन्युष्णैर्विरुध्यन्ते वर्जयित्वार्य संज्ञितम्। उष्णैः रौद्रैः करणैः उष्णं मधु उष्णार्तं रौद्रपीडितं जनं विषान्वयात् विषतुल्यत्वात् अन्यात्। नवपुराणं मधु गुणाः इति किमपि बहु अस्ति, केवलं पठनं भवति। माक्षिकं मधु, पौत्तिकं मधु, काषायाम्लं मधुरं, नवं मधु। यथा मधुररसस्य विषये उष्णं सहोष्णं काले वा स्या स्वयम् उष्णमथापि वा अमं मधु मनुष्याणां विषवत् तापदायकं भवति इति। आमं मधु मनुष्याणाम्। अस्तु, दण्ड निहत्य किमपि मधुरस्य विषये बहु अस्ति। आयुर्वेदविषयाः अपि भवन्ति अत्र। पठनं कर्तुं मया अध्ययनं कृत्वा किमपि विशिष्टमस्ति चेत् तत्र वक्तव्यम्। वसन्त क्षम्यताम् अर्जुनस्य एकस्य नाममपि मधुसूदनः इति अभवत्। मधुसूदनः विवरणं मधुसूदनः इति कृष्णस्य खलु? आम्, कृष्णस्य मधुनामक राक्षसः आसीत्। मधुनामक राक्षसं यः सूदयति नाशयति इति मधुसूदनः। आम्, अस्तु, एवं तत्र मधु इति विषये सामान्यतया दृष्टं। भवतु, एतावत् भवतु। माधवो मधुः तत्र स्वीट् तादृशम् अस्ति। तादृशं किं किम् अस्ति, अथवा यद्यद् मधुरं भासते तत्तु परमात्मनः एव अस्ति। माधुर्यं वस्तुतः माधुर्यं कस्य? परमात्मनः एव। यदा कश्चन प्रीत्या आगच्छति, हृदये माधुर्यम् अनुभूयते, तर्हि परमात्मैव अस्ति सः इति। इत्युक्ते केनचित् माधुर्यं प्राप्तम् इति वयं चिन्तयामः। यथा आम्रफलं मधुरम् इति चिन्तयामः। माता प्रीत्या आम्रफलं ददाति, किन्तु तत्र मधुरं किमस्ति? परमात्मैव मधुरं। वयं तन्न जानीमः। आम्रफलं मधुरम् इति चिन्तयामः। तदेव आम्रफलं 10 वारं खादामः चेत् मधु मधु न भवति। मधु मधु नहीं होता। तथा भवति। अथवा शर्करा मधुरा,
किन्तु वस्तुतः मधुरः भगवान् एव अस्ति। यदि तमेव शर्करां बहुवारं खादामः चेत् सा एव मधुः तत्र अनारोग्यकरी भवति। अतः वस्तुतः मधुः किमस्ति? सर्वत्र विद्यमानमाधुर्यं, सर्वत्र विद्यमान आनन्दः, तदेव परमात्मा अस्ति। तदेव प्राप्तुं सर्वेपि इच्छन्ति। मम वर्त्मानो वर्तन्ते मनुष्याः पार्थ सर्वशः, सर्वेपि ममैव मार्गे गच्छन्ति। किमर्थं? सर्वेपि इच्छन्ति माधुर्यं, हृदये माधुर्यं, परिवारे माधुर्यं, विहारे, प्रवासे, प्रमादे, सर्वत्र किमपि भवतु सर्वत्र माधुर्यम् इच्छामः। अतः मधुः अतीन्द्रियः इति अग्रे शब्दादिरहितत्वाद् इन्द्रियाणाम् अविषय इति अतीन्द्रियः। शब्दादिरहितत्वात्, यस्य शब्दादि एव नास्ति, शब्द स्पर्श रूप रस गन्ध इति नास्ति, अतः इन्द्रियाणां विषयः नास्ति, अप्रमेयः इति उक्तं खलु। तत्र अमेयः अप्रमेयः, यस्य प्रमाणं नास्ति, पंच इंद्रिय गोचरत्वं नास्ति, अतः अतीन्द्रियः, इन्द्रियादपि अतीतः, मोर देन तत्र अस्ति सुखम् आत्यन्तिकं यत्तद् बुद्धिग्राह्यम् अतीन्द्रियम् सुखम् वेत्ति यत्र आत्यन्तिकं। न चैवायं स्थितश्चलति तत्त्वतः। तत्र भगवद्गीतायाम् अस्ति खलु, षष्ठ किमिति? सुखम् आत्यन्तिकं यत्तद् बुद्धिग्राह्यम् अतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः। आत्मसंयोग ध्यान योग अस्ति। तस्य अग्रे पृष्ठे के श्लोकाः सन्ति? अत्र योगी विषये वदति यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यच्चित्तस्य युञ्जतो योगम आत्मना यत्र उपरमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन् आत्मनि तुष्यति सुखम् अस्तु भवतु। आत्यन्तिकं यत्तद् बुद्धिग्राह्यम् इन्द्रियं तत्र अस्ति। इन्द्रियं तत्र कः श्लोकः? कतमः श्लोकः? 21तमः। 21 षष्ठाध्याये। इत्युक्ते योगिनः स्थितिः तथा भवति इति। तत्र अतीन्द्रियम् अस्ति। अस्तु, अधुना इन्द्रियम् अतीन्द्रियम् इति शब्दस्य तत्र वदति, क्षम्यतां, तत्र वदति यत् योगी इन्द्रियाणाम् अपसरति आत्मने अस्ति। इन्द्रियाणाम् अपसरति इन्द्रियाणाम्। आम्, तत्र एवमस्ति। अधुना अतीन्द्रियम् इति शब्दस्य इन्द्रियाणि कानि? पंच इन्द्रियाणि, ज्ञानेन्द्रियाणि, कर्मेन्द्रियाणि इति। तत्र अतीन्द्रियः इति मुख्यरूपेण तत्र ज्ञानेन्द्रियविषये उच्यते। ज्ञानेन्द्रियाणां किं स्थितिः अस्ति वा? स्थितिः अस्ति वा? किम् अतीन्द्रियता इति? स्थितिः भवति वा? स्थितिः न, एतत्तु परमात्मनः नाम अस्ति। एकम् इत्युक्ते अतीन्द्रियः इत्युक्ते इन्द्रियैः अग्राह्यः इत्यर्थः। इन्द्रियस्य यथा वायुः नेत्र तत्र अतीतचक्षुः इति, इत्युक्ते चक्षुषा सः ग्रहीतुं न शक्यते खलु। वायुः अतीतचक्षुः, आकाशः अतीन्द्रियः, मनसा ज्ञातुं शक्यते। आकाशः अस्ति इति मनसा वक्तुं शक्नुमः। पुनः एवम् अतीन्द्रियः इति तत्र पुनः वक्तव्यम् अस्ति चेत् इन्द्रिय सूर्यः इति अस्ति। सूर्यस्य शब्दः इति भवति वा? भवितुमर्हति। इत्युक्ते सूर्यः
सूर्यस्य किमपि टेस्ट् भवति अथवा किमपि वक्तुं शक्यते, गन्धः इत्यादि चिन्तयामः चेत् वयं यद्यद् गृह्णीमः जगति तत्सर्वम् इन्द्रियमाध्यमैः एव ज्ञायन्ते। केऽपि विषयाः भवन्तु, आकाशे तत्र भूमौ केऽपि पदार्थाः भवन्तु, इन्द्रियग्राह्यमस्ति। पुनः मनसापि किञ्चित् गृह्णीमः, तदेव गणितमाध्यमेन तत्र मैथमेटिकल तत्र कैलकुलेशन्स इत्यादि द्वारा मनः इति एकम् इन्द्रियमस्ति, तद्वारा अपि जानीमः। यथा प्रत्यक्षप्रमाणेन किञ्चित्, पुनः अनुमानप्रमाणेन किञ्चित्। अनुमानम् इत्युक्ते लाजिकली किञ्चित् अस्ति इति जानीमः, किञ्चित् प्रत्यक्षेण प्रत्यक्षरूपेण एव जानीमः। तदेव प्रत्यक्षरूपेण नेत्रेण पश्यामि, कर्णेन शृणोमि, नासिकया जिघ्रामि, हस्ते तत्र हस्तेन स्पृशामि, एवं जिह्वया आस्वादयामि इत्येवं भिन्न इन्द्रियैः भिन्न विषयं गृह्णीमः। तदा अयं विषयः एवमस्ति इति ज्ञायते। यः विषय ऐसा है एवं तत्र ज्ञायते। तर्हि एषः एतस्य भगवतः दर्शनं केन इन्द्रियेण कथं भवति इति वक्तव्यम्। किस इंद्रिय से कैसे होता है, एवं अनुभविनः ये अपश्यन् तैः वक्तव्यम् इति अस्ति। तदा किं वक्तुं शक्यते, यदा विष्णुः इति साक्षात् पुरतः आसीत्, पुरतः एव यदि भवति तर्हि तथापि पुरतः अस्ति चेदपि तं पूर्णतया जानन्ति वा, पूर्ण रूप से यथा अस्ति तथा अवगच्छन्ति वा। यथा देवताः तेषां कष्टनिवारणार्थं विष्णोः सम्मुखमेव गच्छन्ति। विष्णुः चतुर्भुजरूपेण वा केनापि रूपेण भवति, ते नेत्रेण किमपि पश्यन्ति, नासिकया किमपि माधुर्यं भवति, तत्र सर्वेपि इन्द्रियाणि प्रसन्नानि भवन्ति विष्णोः पुरतः भवनेन। किन्तु विष्णुः गृहीतः भवति वा, विष्णोः ग्रहणं तेषां भवति वा। उन इंद्रिय विष्णु को अच्छे तरीके से ग्रहण कर लेते हैं क्या? नास्ति। इंद्रिय प्रसन्नता भवितुम् अर्हति। यथा सुन्दरं रूपं दर्शनेन नेत्रं प्रसन्नं भवतु, किन्तु विष्णोः ग्रहणं भवति वा, एषः एव विष्णुः इति ज्ञातुं शक्यते वा इति चेत् नास्ति। अतीन्द्रियः इति। यथा पुरतः विद्यमानः तत्र एकः तत्र कृष्णः अस्ति, दुर्योधनः अपि तमेव कृष्णं पश्यति, अर्जुनः अपि तमेव कृष्णं पश्यति। अर्जुन दुर्योधन द्वौ अपि तमेव कृष्णं पश्यतः, किन्तु अर्जुनस्य कृते कृष्णः यादृशः गोचरः अस्ति, दुर्योधनस्य कृते तादृशः नास्ति। तथैव तत्र अस्माकम् इन्द्रियं एकं वस्तु जगति विद्यमानं पश्यामः चेत् तत् सम्यक् रूपेण ज्ञातव्यं चेत् यत् तात्विकपदार्थः यदस्ति, वस्तुतः यदस्ति तत् अतीन्द्रियमेव अस्ति, इन्द्रियातीतमेव अस्ति, इंद्रिय से अगोचर ही है। यह शक्तिः पृष्ठे विद्यमान शक्तिः अस्ति। अतः एव कंचन गुरुं दृष्ट्वा कश्चन भावनया भावुक हो जाता है, भावुकः भवति। अन्यः तमेव गुरुं दृष्ट्वा केवलं पश्यति, केवल देखता है। कश्चन अन्यः तमेव गुरुं दृष्ट्वा क्रुध्यति, कोई और उसी गुरु को देखकर क्रोधी हो जाता है, तमेव दृष्ट्वा क्रुध्यति, तमेव गुरुं दृष्ट्वा अन्यः संतृप्तः भवति, तमेव गुरुं दृष्ट्वा अन्यः भावुकः भवति। भावुकः इत्युक्ते दृष्ट्वा रोदिति, एकैकः एकैकं पश्यति, किन्तु वस्तुतः यः अस्ति तं द्रष्टुम् अतीन्द्रियः, सः इन्द्रियैः अगोचरः इति एकम् अस्ति। यथा इन्द्रियाणामपि बलम्, इन्द्रियाणामपि गोचरत्वं तेन भवति। इन्द्रियमेव सः प्रकाशयति, इन्द्रियाणि जगदिदं प्रकाशयन्ति।
ऑल इंद्रियास, तत्र इंद्रिया, सभी इंद्रिय जगत को दिखाते हैं, किंतु इंद्रियों को कौन दिखाता है? इंद्रियान कह दर्शयति, इंद्रियान द्रष्टुम योग्यान कह करोति, स एव परमात्मा अस्ति इति। एवं अतीन्द्रियः महामायः महोत्साहः महाबलः इति नामत्रये महा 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 इति अस्ति। महत् इति, महत् इत्युक्ते बृहत्, महत्, महा, मायः उत्साहः बलः इति, मायः महामायः बहु मायावी अस्ति इति। एकस्मिन् सेकेण्ड् मध्ये यत् किमपि कर्तुं शक्नोति, अथवा एकस्मिन् क्षणे यत् किमपि परिवर्तयितुं शक्नोति, महामायः। महोत्साहः, उत्साहस्तु अनन्त उत्साहः अस्ति, अथवा तस्य आगमने, तस्य दर्शने अस्माकम् उत्साहः वर्धते। मम माया दुरत्यया इत्यपि अस्ति, तस्य माया बहु महती अस्ति। माया यदा कदापि यत् किमपि कर्तुं शक्नोति, ज्ञानिनमपि अज्ञानिनं कर्तुं शक्नोति, बलवन्तमपि निर्बलं कर्तुं शक्नोति, अथवा निर्बलमपि बलवन्तं कर्तुं शक्नोति, सत्यमपि अन्यथा भवितुं कर्तुं शक्नोति। एवं महामायः, महोत्साहः, उत्साहः, महाबलः, बलमपि बहु अस्ति यस्य, सः महाबलः इति। अत्र किमस्ति शब्दादीना, तत्र माया विनामपि, मायाविनामपि मायाकारित्वात्, मायाविनः सन्ति तेषामपि मायावी अस्ति। यथा ब्रह्मा भागवते आगच्छति, ब्रह्मा तत्र तत्र मायां किमपि मायावी कर्तुं श्रीकृष्णम् अपि तत्र अन्यथा कर्तुं सः प्रयत्नम् अकरोत् इति। तत्र मायाविनामपि मायावी एषः अस्ति इति तत्र भागवतकथादिषु श्रूयते। पुनः मम माया दुरत्यया महामायः जगदुत्पत्तिस्थितिलयार्थम् उद्युक्तत्वात् महोत्साहः निरन्तरं स्थिति सृष्टि लय एतदर्थं निरन्तरम् उद्युक्तः भवति इति महोत्साहः। बलानामपि बलिनामपि बलवत्वात् महाबलः, बलिनामपि बलवत्वात् महाबलः इति। एवं महाबलः इति चर्चितुं भवतु। एतादृशम् एकनाम श्रवणेन नावगम्यते, नाम एकवारं चर्चयामः चेदपि न अवगम्यते। मनःशुद्धिः यावत्पर्यन्तं न भवति तावत्पर्यन्तम् एतानि नामानि न ज्ञायन्ते इति तत्र गुरूणां वचनमस्ति। अस्माकं मनःशुद्धिः नास्ति, अतः तादृशं माधुर्यं नानुभूयते, ऐसे मधुरता अनुभव नहीं होता। अतः एव वयं 1 घण्टा विष्णु सहस्रनाम पठामः, अग्रिमक्षणे अन्यस्य विषयभोगस्य चिन्तनं भवति। किमर्थम्? अत्र माधुर्यम् अस्ति चेत् तद्विषये चिन्तनं किमर्थं भवति? अत्र माधुर्यं नानुभूतमस्ति, अतः एव अतीन्द्रियम् अस्ति इदम्। अतः इन्द्रियैः ग्राह्यं शब्दं श्रुत्वा कथं माधुर्यम् अनुभूयते? एतानि शब्दानि, एतानि नामानि अतीन्द्रियाणि, अतीन्द्रियनामानि सन्ति। वयम् इन्द्रियैः यद् गृह्णीमः तत् कथं मधुरं भासते? माधुर्यं तस्य नास्ति, अतीन्द्रियम् अस्ति। एतानि नामानि सर्वाणि अतीन्द्रियाणि, अतीन्द्रियनामः। तादृशम् अतीन्द्रियं नाम ज्ञातुम् इन्द्रियाणाम् एव केवलम् अस्तित्वं पर्याप्तं नास्ति, इन्द्रियादपि अतीतं ज्ञातुं तादृश मनःशुद्धिः, वाक्शुद्धिः सर्वं भवेदिति एकं स्मृत्वा विरमामि। भवतु। समापयामि वा? श्रीकृष्णार्पणमस्तु। अन्य किम्? किम् आसीत् अतीन्द्रियविषये?
कोशे अतीन्द्रियविषये कोशे श्वः पश्यामः। आम् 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 अतीन्द्रियम् इति विषये श्वः ज्ञायते। अधुना समापयामि। आम् अस्तु, धन्यवादः। धन्यवादः धन्यवादः। सर्वेण वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु।